सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ एकसप्ततितमोऽध्यायः। श्रीशुक उवाच युधिर्यतमाकर्ण्य देवर्षेरुद्धवो ब्रवीत् सभ्यानां मतमाज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच यदुक्तं ऋषिणा देव साचिव्यं यक्ष्यतस्त्वया कार्यं पैतृष्वसेयस्य रक्षा च शरणैषिणां यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो अतो जरासुतजय उभयार्तो मतो मम अस्माकं च महानर्तो एतेनैव भविष्यति यशश्च तव गोविन्द राज्ञो बद्धान् विमुञ्चतः स वै दुर्विषगो राजा नागायुतसमो बले बलिनामपि चान्येषां भीमं समबलं विना द्वैरते स तु जेतव्यो मा शताक्षौहिणीयुतः ब्रह्मण्यो अभ्यर्थितो विप्रैः न प्रत्याज्ञाति कर्हिचित् ब्रह्मवेषधरो गत्वा तं भिक्षेत वृकोदरः अनेष्यति न सन्देहो द्वैरते तव सन्निधौ निमित्तं परं येषस्य विश्वसर्गनिरोधयोः हिरण्यगर्भः शर्वश्च कालस्यारूपिणस्तव गायन्ति ते विशदकर्मगृहेषु देव्यो राज्ञां स्वशत्रुवधमात्मविमोक्षणं च गोप्यश्च कुञ्जरपतेर्जनकात्मजायाः पित्रोश्च लब्धशरणा वयं च जरासन्धवदः कृष्ण भूर्यर्तायोपकल्पते प्रायः पाकविपाकेन तव चाभिमतः क्रतुः। श्रीशुक उवाच उद्धववचो राजन् सर्वतो भद्रमच्युतं देवर्षिर्यदुवृत्ताश्च कृष्णश्च प्रत्यपूजयन् अताद्दिशत् प्रयाणाय भगवान् देवकीसुतः भृत्यान् दारुकजैत्रादीन् अनुज्ञाप्य गुरून् विभुः निर्गमय्यवरोधान् स्वान् ससुतान् सपरिच्छदान् सङ्कर्षणमनुज्ञाप्य यदुराजं च शत्रुघ्न सोतोपनीतं स्वरतम् आरुहद्गरुडध्वजं ततो रथद्विपभटसाधिनायकैः करालया परिवृतात्मसेनया मृदङ्गभैर्यानकशङ्कं गोमुखैः प्रघोषघोषितककुभो निराक्रमत् नृवाजिकाञ्चनशिबिकाभिरच्युतं सहात्मजाः पतिमनुसुवृताययुः वराम्बराभरण विलेपनस्रजः सुसंवृतान् चर्मपाणिभिः नरोष्ट्रगोमहिषिकराश्वतर्यनः करेणुभिः परिजनवारयोषितः स्वलङ्कृताः कटकुटिकम्बलां बरादियुपस्कराययुरादियुज्य सर्वतः बलं बृहद्वजपटछत्रचामरैः वरायुधाभरणकिरीटवर्मभिः दिवांशुभिस्तुमुलरवं बभौरवेः यतार्णवः क्षुभिततिमिङ्गिलोर्मिभिः अतो मुनिर्यदुपतिना सभाजितः
प्रणम्य तं हृदि विदधद्विहाय सा निशम्य तद्व्यवसितमाहृतार्हणो मुकुन्दसन्दर्शननिर्वृतेन्द्रियः राजदूतमुवाचेदं भगवान् प्रीणयन् गिरा मा वैष्टधूतभद्रं वो घातयिष्यामि मागधम् इत्युक्तः प्रस्थितो धूतो यतावदवधन् नृपान् तेऽपि सन्दर्शनं शौरेः प्रत्येक्षण्यन्मुमुक्षवः आनर्तसौवीरमरुन् तीर्त्वा विनशनं हरिः गिरिन्नधीरतीयाय पुरग्रामव्रजाकरान् ततो दृशद्वतीं तीर्त्वा मुकुन्दोत्त सरस्वतीं पञ्चालानथ मत्स्यांश्च शक्रप्रस्थमतागमत् तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम् अजातशत्रुर्निरगात् सोपाध्याय सुहृद्भृतः गीतवादिद्रघोषेण ब्रह्मघोषेण भूयसा अव्ययात् स हृषीकेशं प्राणाः प्राणमिवादृतः दृष्ट्वा विक्लिन्नहृदयः कृष्णं स्नेहेन पाण्डवः चिराद् दृष्टं प्रियतमं सस्वजेत पुनः पुनः दोर्भ्यां परिष्वज्य रमामलालयं मुकुन्दगात्रं नृपतिर्हताशुभः लेभे परां निर्वृतिमश्रुलोचनो हृष्यत्तनुर्विस्मृतलोकविभ्रमः तं मातुलेयं परिरभ्य निर्वृतो भीमस्मयन् प्रेमजवाकुलेन्द्रियः यमौ किरीटी च सुहृत्तमं मुदा प्रवृद्धबाष्पाः परिरेभिरेच्युतम् अर्जुनेन परिष्वक्तो यमाभ्यामभिवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानितो मानयामास कुरु सृञ्जय केकयान् सूतमागधगन्धर्वा वन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणापणवगोमुखैः ब्राह्मणाश्चारविन्दाक्षं तुष्टुवुर्ननृतुर्जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणिः संस्तूयमानो भगवान् विवेशालङ्कृतं पुरं संसिक्तवर्त्मकरिणामदगन्धतोयैः चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिर्नवधुकूलविभूषणस्रग् गन्धैर्नृभिर्युवतिभिश्च विराजमानम् उद्दीप्तदीपबलिभिः प्रतिसद्मजाल निर्यातधूपरुचिरं विलसत्पताकं मूर्धन्यहेमकलशैरजतोरुशृङ्गैः जुष्टं ददर्श भवनैः कुरु राजधाम प्राप्तं निशम्य नरलोचनपानपात्रम् औत्सुक्यविश्लतितकेशदुकूलबन्धाः सद्यो विसृज्य गृहकर्मपतिंश्च तल्पे द्रष्टुं ययोर्युवतयः स्म नरेन्द्रमार्गे तस्मिन् सुसङ्कुलयिभाश्वर तद्विबद्भिः कृष्णं सभार्यम् उपलभ्य गृहादिरूढाः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुर्वुत्स्मय वीक्षितेन ऊचुस्त्रियः पतिनिरीक्ष्य मुकुन्दपत्नीः तारायतोडुपसहा किमकार्यामोभिः यच्चक्षुषां पुरुषमौलिरुधारहास लीलावलोककलयोत्सवमातनोति
तत्र तत्रोपसङ्गम्य पौरामङ्गलपाणयः चक्रुस्सपर्यां कृष्णाय श्रेणीमुख्याः तेन सह अन्तःपुरजनैः प्रीत्या मुकुन्दः पुल्ललोचनैः ससम्भ्रमैरभ्युपेतः प्राविशद्राजमन्दिरं पृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतात्मोत्थाय पर्यङ्कात् सस्नुषा परिषस्वजे गोविन्दं गृहमानीय देवदेवेशमादृतः पूजायां नाविदत्कृत्यं प्रमोदोपहतो नृपः पितृष्वसुर्गुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनं स्वयं च कृष्णया राजन् भगिन्या चाभिवन्दितः श्वश्वा सञ्चोदिता कृष्णा कृष्णपत्नीश्च सर्वशः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा काळिन्दीं मित्रविन्दां च शैभ्यां नाग्नजितिं सतीम् अन्याश्चाभ्यागता यास्तु वासशृङ्मण्डनादिभिः सुखं निवासयामास धर्मराजो जनार्दनं ससैन्यं सानुगामात्यं सभार्यं च नवं तर्पयित्वा काण्डवेन वह्निं फाल्गुनसंयुतः मोचयित्वा मयं येन राज्ञी दिव्या सभा कृता उवास कतिचिन्मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फाल्गुनेन भटैर्वृतः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णस्येन्द्रप्रस्थगमनं नाम एकसप्ततितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ द्विसप्ततितमोऽध्यायः। श्रीशुक उवाच एकदा तु सभां मध्ये आस्थितो मुनिभिर्वृतः ब्राह्मणैः क्षत्रियैर्वैश्यैः भ्रातृभिश्च युधिष्ठिरः आचार्यैः कुलवृद्धैश्च ज्ञातिसम्बन्धिबान्धवैः शृण्वताम् एव चैतेषाम् आभाष्येदमुवाचः। युधिष्ठिर उवाच क्रतुराजेन गोविन्द राजसूयेन पावनीः यक्ष्ये विभूतिर्भवतः तत्सम्पादयनः प्रभो त्वत्पादुके अविरतं परिये चरन्ति ध्यायन्त्यभद्रनशने शुचयो गृह्णन्ति विन्दन्ति ते कमलनाभभवापवर्गम् आशासते यदि ताशिष ईशनान्ये तद्देवदेव भवतश्चरणारविन्द सेवानुभावमिह पश्यतु लोकयेशः ये त्वां भजन्ति न भजन्त्युतवोभयेषां निष्ठां प्रदर्शय विभो कुरु सृञ्जयानां न ब्रह्मणः स्वपरभेदमतिस्तव स्यात् सर्वात्मनः समदृशस्व सुखानुभूतेः संसेवतां सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न विपर्ययोत्रः। श्रीभगवानुवाच सम्यग् व्यवसितं राजन् भवता शत्रुकर्षण कल्याणी येन ते कीर्तिः लोकान् अनुभविष्यति ऋषीणां पितृदेवानां सुहृदामपि नः प्रभो सर्वेषामपि भूतानां ईप्सितः क्रतुराडयं विजित्य नृपतिं सर्वान् कृत्वा च जगतीं वशे संभृत्य सर्वसंभारान्
आहरस्व महाक्रतुं ये ते भ्रातरो राजन् लोकपालांश सम्भवाः जितोऽस्म्यात्मवता तेऽहं दुर्जयो यो कृतात्मभिः न कश्चिन्मत्परं लोके तेजसा यशसा श्रिया विभूतिभिर्वाभिभवेद् देवोऽपि किमु पार्थिवः। श्रीशुक उवाच निशम्य भगवद्गीतं प्रीतः पुल्लमुकाम्बुजः भ्रातॄन् दिग्विजये युङ्क्त विष्णुतेजोपबृंहितान् सह देवं दक्षिणस्याम् आदिशत्सहसृञ्जयैः दिशि प्रतीच्यां नकुलम् उदीच्यां सव्यसाचिनं प्राच्यां वृकोदरं मत्स्यैः केकयैः सह मद्रकैः ते विजित्य नृपान् वीरा आजह्रुर्दिग्भ्यवोजसा अजातशत्रवे भूरि द्रविणं नृपयक्ष्यते श्रुत्वा जितं जरासन्दं नृपतेर्ध्यायतो हरिः आहोपायं तमेवाद्य उद्धवोऽयमुवाचः भीमसेनो अर्जुनः कृष्णो ब्रह्मलिङ्गधरास्त्रयः जग्मुर्गिरिव्रजं तात बृहद्रथसुतो यतः ते गत्वातिथ्यवेलायां गृहेषु गृहमेदिनं ब्रह्मण्यं समयाचेरन् राजन्या ब्रह्मलिङ्गिनः राजन् विद्यातिथीन् प्राप्तान् अर्तिनो दूरमागतान् तन्नः प्रयच्छ भद्रं ते यद्वयं कामयामहे किं दुर्मर्षं तितिक्षूणां किमकार्यमसाधुभिः किं न देयं वदान्यानां कः परः समदर्शिनां यो नित्येन शरीरेण सतां गेयं यशो ध्रुवं नाचिनोति स्वयं कल्पः स वाच्य शोच्य एव सः हरिश्चन्द्रो रन्तिदेव उञ्च वृत्तिशिभिर्बलिः व्याधः कपोतो बहवो ह्यध्रुवेन ध्रुवं गताः। श्रीशुक उवाच स्वरैराकृतिभिस्तांस्तु प्रकोष्ठैर्ज्याहतैरपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वान् चिन्तयत् राजन्यबन्धवो ह्येते ब्रह्मलिङ्गानि बिभ्रति ददामि भिक्षितं तेभ्य आत्मानम् अपि दुस्त्यजम् बलेर्नो श्रूयते कीर्तिः वितताद्दिक्ष्वकल्मषा ऐश्वर्याद् ब्रह्मशितस्यापि विप्रव्याजेन विष्णुना श्रियं जिहीर्षतीन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महिं प्रादाद् वार्यमाणोऽपि दैत्यराट् जीवता ब्राह्मणार्ताय कोन्वर्तः क्षत्रबन्धुना देहेन पतमानेन नेहता विपुलं यशः यद्युधारमतिः प्राह कृष्णार्जुनवृकोदरान् हे विप्राव्रियतां कामो दधाम्यात्मशिरोऽपि वः। श्रीभगवानुवाच युद्धं नो देहि राजेन्द्र द्वन्द्वशो यदि मन्यसे युद्धार्थिनो वयं प्राप्ता राजन्यान्नकाङ्क्षिणः असौ वृकोदरः पार्थः तस्य भ्रातार्जुनो ह्ययम् अनयोर्मातुलेयं मां कृष्णं जानीहि ते रिपुम् एवमावेदितो राजा जगासोच्चैः स्म मागधः आगचामर्षितो मन्दा युद्धं तर्हि ददामि वः न त्वया भीरुनो योत्स्ये युधि विक्लवचेतसा मथुरां स्वपुरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु वयसा तुल्यो नातिसत्त्वो न मे समः अर्जुनो न भवेद्योद्धा भीमस्तुल्यबलो मम इत्युक्त्वा भीमसेनाय
प्रादाय महतीं गदां द्वितीयां स्वयमादाय निर्जगाम पुरात् बहिः ततः समेकले वीरो संयुक्ता वितरेतरो जग्नतोर्वज्रकल्पाभ्यां गदाभ्यां रणदुर्मदो मण्डलानि विचित्राणि सव्यं दक्षिणमेव च चरतो शुशुभे युद्धं नटयोरिव रङ्गिनोः ततश्चटचटा शब्दो वज्रनिष्पेषसन्निभः गदयोः क्षिप्तयोर्राजन् दन्तयोरिव दन्तिनोः ते वै गदे भुजज्जवेन निपात्यमाने अन्योन्यतोंसकटिपाद करोरुजत्रून् चूर्णी बभूवतुरुपेत्य यतार्कशाके संयुध्यतोर्द्विरदयोरिव दीप्तमन्वोः इत्थं तयोः प्रगतयोर्गदयोर्नृवीरो क्रुद्धौ स्वमुष्टिभिरयस्पर्शैरपिष्टां शब्दस्तयोः प्रहरतोरिभयोरिवासीत् निर्घातवज्रपरुषस्थलताडनोत्तग तयोर्येवं प्रहरतोः समशिक्षाभलौझसोः निर्विशेषमभुद्युद्धम् अक्षीणजवयोर्नृप एवं तयोर्महाराज युध्यतो 27 दिनानि निरगंस्तत्र सुहृद्मन्निशितिष्ठतोः एकदा मातुलेयं वै प्रागराजन्वृकोदरः न शक्तोऽहं जरासन्दं निर्जेतुम् इति माधव शत्रोर्जन्ममृति विद्वान् जीवितं च जराकृतं पार्थमाप्याययन् स्वेन तेजसा चिन्तयद्हरिः सञ्चिन्त्यारिवतोपायम् भीमस्यामोघदर्शनः दर्शयामास विटपं पाटयन् इव संज्ञयां तद्विज्ञाय महासत्त्वो भीमः प्रहरतां वरः गृहीत्वा पादयो शत्रुं पातयामास भूतले एकं पादं पदाक्रम्य दोर्भ्यामन्यं प्रगृह्य सः गुदतः पाटयामास शाकां इव महागजः एकपादोर्वृष्ण कटिपृष्ठस्तनां सखे एकबाह्वक्षिभ्रूकर्णे शकले ददृशुः प्रजाः हाहाकारो महानासीत् निहते मगधेश्वरे पूजयामास तुर्भीमं परिरभ्य जयाच्युतौ सह देवं तत्तनयं भगवान् भूतभावनः अभ्यषिञ्च धमेयात्मा मगधानां पतिं प्रभुः मोचयामास राजन्यान् समृद्धामागधेन ये। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे जरासन्धवधो नाम 72तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 73तमोऽध्यायः। श्रीशुक उवाच अयुते द्वेषतान्यष्टौ लीलया युधि निर्जिताः ते निर्गता गिरिद्रोण्यां मलिनामलवाससः क्षुत्क्षामाशुष्कवदनाः संरोधपरिकर्षिताः तदृशुस्ते घनश्यामं पीतकौशेयवाससं श्रीवत्साङ्कं चतुर्बाहुं पद्मगर्भारुणीक्षणं चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं
पद्महस्तं गदाशङ्ख रताङ्गैरुपलक्षितं किरीटहारकटक कटिसूत्राङ्गदाचितं भ्राजद्वरमणिग्रीवं निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां रम्बन्त इव बाहुभिः प्रणीमुर्हत पाप्मानो मूर्धभिः पादयोर्हरेः कृष्णसन्दर्शनाह्लाद ध्वस्तसंरोदनक्लमाः प्रशशंसुः ऋषिकेशं गीर्भिः प्राञ्जलयो नृपाः राजानौचुः नमस्ते देवदेवेश प्रपन्नार्तिहराव्यय प्रपन्नान् पाहि नः कृष्ण निर्विन्नान् घोरसंवृतेः नैनं नातान् वसूयामो मागधं मधुसूदन अनुग्रहो यद्भवतो राज्ञां राज्यच्युतिर्विभो राज्यैश्वर्यमदोन्नद्धो न श्रेयो विन्दते नृपः त्वन्मायामोहितो नित्या मन्यते सम्पदोचलाः मृगतृष्णां यथा बाला मन्यन्त उदकाशयम् एवं वैकारिकीं मायाम् अयुक्ता वस्तु चक्षते वयं पुरा श्रीमदनष्टदृष्टयो जिगीषया इतरेतरस्पृधः ग्नन्तः प्रजास्वातिनिर्घृणः प्रभो मृत्युं पुरस्त्वाविगणय्य दुर्मदाः तयेव कृष्णाद्य गभीररंहसा दुरन्तवीर्येण विचालिता श्रियः कालेन तन्वा भवतोऽनुकम्पया विनष्टदर्पाश्चरणौ स्मरामते अतो न राज्यं मृगतृष्णिरूपितं देहेन शश्वत्पतता रुजाम्बुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनं तं नः समादिशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरम्येत अपि संसरताम् इह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुक उवाच संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः तानाह करुणस्तात शरण्यलक्ष्णया गिरा। श्रीभगवान् उवाच अद्य प्रभृतिवो भूपा मय्यात्मन्यखिलेश्वरे सुदृढा जायते भक्तिः बाढमाशंसितं तथा दिष्ट्या व्यवसितं भूपा भवन्तर्तभाषिणः श्रियैश्वर्यमदोन्नाहं पश्य उन्मादकं नृणां हैहयो नगुषो वेनो रावणो नरकोपरे श्रीमदाद्भ्रंशितास्तानाद् देवदैत्यनरेश्वराः भवन्त एतद्विज्ञाय देहाद्युत्पाद्यमन्तवत् मां यजन्तोध्वरैर्युक्ताः प्रजाधर्मेण रक्षत सन्तन्वन्तः प्रजातन्तून् सुखं दुःखं भवाभवौ प्राप्तं च सेवन्तो मच्चित्ता विचरिष्यत उदासीनाश्च देहादौ आत्मा रामादृतौ रताः मय्यावेश्य मनः सम्यङ् मामन्ते ब्रह्मयास्यत। श्रीशुक उवाच इत्यादिश्य नृपान् कृष्णो भगवान् भुवनेश्वरः तेषां न्ययुङ्क्तपुरुषान् स्त्रियो मज्जनकर्मणि सपर्यां कारयामास सह देवेन भारत नरदेवोचितैर्वस्त्रैः भूषणैस्रग्विलेपनैः भोजयित्वा वरान्येन सुस्नातान् समलङ्कृतान् भोगैश्च विविधैर्युक्तान्
ताम्बूलाद्यैर्नृपोचितैः ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः विरेजुर्मोचिताः क्लेशात् प्रावृडन्ते यताग्रहाः रतान् सदश्वानारोप्य मणिकाञ्चनभूषितान् प्रीणय्य सूनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत् त एवं मोचिताः कृच्छ्रात् कृष्णेन सुमहात्मना ययोस्तमेव ध्यायन्तः कृतानि च जगत्पतेः जगतुः प्रकृतिभ्यस्ते महापुरुषचेष्टितं यतान्वशासद्भगवान् तथा चक्रुरतन्त्रिताः जरासन्दं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सहदेवेन पूजितः गत्वा ते काण्डवप्रस्थं शङ्कान् दद्मुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदां चासुकावहाः तच्छ्रुत्वा प्रीतमनसः इन्द्रप्रस्थनिवासिनः मेनिरे मागधं शान्तं राजा चाप्तमनोरथः अभिवन्द्यातराजानं भीमार्जुनजनार्दनाः सर्वमाश्रावयाञ्चक्रुः आत्मना यदनुष्ठितं निशम्य धर्मराजस्तत् केशवेनानुकम्पितम् आनन्दाश्रुकलामुञ्चन् प्रेम्णानोवाच किञ्चन। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णाद्यागमने 370तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।